श्रीमन्महामङ्गलमूर्तये नमः। श्रीगुरुभ्यो नमः। श्रीसरस्वत्यै नमः। हरिः ओम्। अस्य श्रीविश्वावसुनाम संवत्सरस्य उत्तरायणे शिशिरऋतौ फाल्गुणमासे शुक्लपक्षे अद्य त्रयोदश्यान्तिथौ वासराद्वासरस्तु भानुवासरे अद्यदिवसनक्षत्रे पुष्यानक्षत्रे महानक्षत्रे शततारानक्षत्रे कुम्भस्थिते श्रीसूर्ये कर्कस्थिते चन्द्रे मिथुनस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानानि तत्सु शोभननामयोगे कौलवनामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्चर्यमाप्नोति वारादायुष्यवर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणात्कार्यसिद्ध्यञ्च पञ्चाङ्गफलमुत्तमम् इत्येतानि स्मरन्नित्यं गङ्गास्नानफलं लभेत्। शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम्। स्वस्ति।